हरी बोल। हो जाने दो, लोड हो जाने दो, लोड स्ट्रीमिंग लाइव हो रहा है। होने दो, लेट इट बी। Thanks. Got it. Yes. Prabhuji, you go back to your screen now. Hare Krishna. Also, we'll do the recording so that we have backup also. I'm doing the recording also. It will go to the cloud server, so not a. Hare Krishna. We are learning Srimad Bhagavatam, important shlokas. So we will learn from first canto, 5th chapter, 11th verse onwards today. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Tat Vak Visargaha Janata Agha Viplavaha Yasmin Pratishlokam Abhaddavati Api Namani Anantasya Yashaha Ankitani Yat Shrunvanti Gayanti Grananti Sadhavaha. Now repeat line by line after me. Tadvag visargo janata Tadvag visargo janataga viplavaha. Tadvag visargo janataga viplavaha. थोड़ा सा मुश्किल है इसलिए 2 बार करेंगे. तद्वाग विसर्गो जनता विप्लवः. तद्वाग विसर्गो जनतागा विप्लवः. यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि. यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि. यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि. यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि. नामान्यनन्तस्य यशोऽङ्कितानि यत्. नामान्यनन्तस्य यशोऽङ्कितानि यत्. Listen and repeat properly. Namanyanantasya yashonkitani yat. नामान्यनन्तस्य यशोऽङ्कितानि यत्. शृण्वन्ति गायन्ति गृह्णन्ति साधवः. शृण्वन्ति गायन्ति गृह्णन्ति साधवः. शृण्वन्ति गायन्ति गृह्णन्ति साधवः. शृण्वन्ति गायन्ति गृह्णन्ति साधवः. 2 लाइन. तद्वाग विसर्गो जनताघ विप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि. तद्वाग विसर्गो जनताघ विप्लवः प्रतिश्लोकम् अबद्धवत्यपि.
नामान्यनन्तस्य यशोंकितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः। नामान्यस्य शृण्वन्ति गायन्ति गृह्णन्ति साधवः। पूरा श्लोक। तद्वाग् विसर्गो जनताघ विप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामान्यनन्तस्य यशोंकितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः। तद्वाग् विसर्गो जनताघ विप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामान्यनन्तस्य यशोंकितानि तया शृण्वन्ति गायन्ति गृह्णन्ति साधवः। Translation. On the other hand, that literature which is full of descriptions of the transcendental glories of the name, fame, forms, pastimes, etc. of the unlimited Supreme Lord is a different creation, full of transcendental words directed towards bringing about a revolution in the impious lives of this world's misdirected civilization. Such transcendental literatures, even though imperfectly composed, are heard, sung, and accepted by purified men who are thoroughly honest. ट्यून में सीखेंगे। ये भी भगवत गीता के दूसरा ट्यून में होगा। त्रिष्टुप छंदस। तद्वाग् विसर्गो जनताघ विप्लवः तद्वाग् विसर्गो जनताघ विप्लवः तद्वाग् विसर्गो जनताघ विप्लवः तद्वाग् विसर्गो यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामान्यनन्तस्य यशोंकितानि यत् नामान्यनन्तस्य यशोंकितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः शृण्वन्ति गायन्ति गृह्णन्ति साधवः शृण्वन्ति गायन्ति गृह्णन्ति साधवः शृण्वन्ति गायन्ति गृह्णन्ति साधवः। 2 लाइन। तद्वाग् विसर्गो जनताघ विप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि तद्वाग् विसर्गो जनताघ विप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि तद्वाग् विसर्गो जनताघ विप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि तद्वाग् विसर्गो जनताघ विप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि
नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नामान्यनन्तशङ्कितानि शृण्वन्ति गृह्णन्ति साधवः नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नामान्यनन्तस्य शृण्वन्ति गायन्ति गृह्णन्ति श्लोक ध्यान से सुनकर अच्छी तरह से दोहराना। तद्वाग्विसर्गो जनताघ विप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः तद्वाग्विसर्गो जनताघ विप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि गायन्ति साधवः। वन मोर टाइम। तद्वाग्विसर्गो जनताघ विप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः तद्वाग्विसर्गो जनताघ विप्लवः यस्मिन् प्रतिश्लोकम् अबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि शृण्वन्ति गायन्ति गृह्णन्ति साधवः। नेक्स्ट वर्स 1.5.12 नैष्कर्म्यम् नैष्कर्म्यम् अपि अच्युत अच्युत वर्जितं न शोभते न शोभते ज्ञानम् अलम् निरञ्जनम् कुतः पुनः शश्वत् अभद्रम् ईश्वरे न च अर्पितम् कर्म यत् अपि अकारणम् लाइन बाय लाइन नैष्कर्म्यम् अप्यच्युत भाववर्जितम् न शोभते ज्ञानम् अलम् निरञ्जनम् कुतः पुनः शश्वत् अभद्रम् ईश्वरे न चार्पितं कर्म यदप्यकारणम् यदप्यकारणम् दो लाइन नैष्कर्म्यम् अप्यच्युत भाववर्जितम् न शोभते ज्ञानम् अलम् निरञ्जनम्
नैष्कर्म्यम् न शोभते अलम निरञ्जनम् अलम निरंजनम अलम निरंजनम कुतः पुनः शश्वत अभद्रम ईश्वरे न चार्पितं कर्म यदप्यकारणम् कुतः पुनः शश्वत् अभद्रमीश्वरे ईश्वरे न चार्पितं कर्म कर्म यदप्यकारणम् पूरा श्लोक नैष्कर्म्यम् अप्यच्युत भाववर्जितम् न शोभते ज्ञानमलं निरञ्जनम् कुतः पुनः शश्वदभद्रम् ईश्वरे न चार्पितं कर्म यद् अप्यकारणम् नैष्कर्म्यम् भाववर्जितं न शोभते ज्ञानमलं निरञ्जनम् निरंजनम शश्वदभद्रम् ईश्वरे कर्म यद्यकारणम् कर्म जदप्य कारणम Translation: knowledge of self-realization, even though free from all material affinity, does not look well if devoid of a conception of the infallible God. What then is the use of fruitive activities which are naturally painful from the very beginning and transient by nature, if they are not utilized for the devotional service of the Lord? Sloka, line by line, second. ये भी तृष्टुप छंदः same too. नैष्कर्म्यम् अप्यच्युत भाववर्जितम् नैष्कर्म्यमप्यच्युत भाववर्जितम् नैष्कर्म्यम् अप्यच्युत भाववर्जितम् अच्युत भाववर्जितम् न शोभते ज्ञानमलं निरञ्जनम् ज्ञानामलं निरञ्जनम् न शोभते ज्ञानमलं निरञ्जनम् शोभते ज्ञानमलं निरंजनम कुतः पुनः शश्वदभद्रम् ईश्वरे कुतः पुनः शश्वतभद्रमनीश्वरे कुतः पुनः शश्वदभद्रम् ईश्वरे कुतः पुनः शश्वतभद्रम् ईश्वरे न चार्पितं कर्म यदप्यकारणम् न चार्पितं कर्म कारणम न चार्पितं कर्म यदप्यकारणम् चार्पितं कर्म कारणम दो लाइन नैष्कर्म्यम् अप्यच्युत भाववर्जितम् न शोभते ज्ञानमलं निरञ्जनम् नैष्कर्म्यमप्यच्युत भाववर्जितम शोभते शोभते ज्ञानमलं निरंजनम निरञ्जनम् नैष्कर्म्यम् अप्यच्युत भाववर्जितम् न शोभते ज्ञानमलं निरञ्जनम् नैष्कर्म्यमप्यच्युत भाववर्जितम् शोभते ज्ञानमलं निरंजनम कुतः पुनः शश्वदभद्रम् ईश्वरे न चार्पितं कर्म यद्यप्यकारणम्
कुतः पुनः शाश्वतः भद्रमेश्वरे अर्पितं कर्म यदप्यकारणम् कारणम् कुतः पुनः शश्वतभद्रम् ईश्वरे न चार्पितं कर्म यदप्यकारणम् कुतः पुनः शाश्वतभद्रमीश्वरे चार्पितं अर्पितं कर्म यदप्यकारणम् कारणम् पूरा श्लोक। नैष्कर्म्यमप्यच्युत भाववर्जितं न शोभते ज्ञानमलं निरञ्जनम् कुतः पुनः शश्वतभद्रम् ईश्वरे न चार्पितं कर्म यदप्यकारणम् नैष्कर्म्यमप्यच्युत भाववर्जितं शोभते शोभते ज्ञानमलं निरञ्जनम् शाश्वत ईश्वरे ईश्वरे अर्पितं कर्म चार्पितं कर्म कारणम् और एक बार। नैष्कर्म्यम् अप्यच्युत भाववर्जितं न शोभते ज्ञानमलं निरञ्जनम्। फिर से एक बार मैं दोहरा रहा हूँ, बाद में आप दोहराना अच्छी तरह से। नैष्कर्म्यम् अप्यच्युत भाववर्जितं न शोभते ज्ञानमलं निरञ्जनम् कुतः पुनः शश्वतभद्रम् ईश्वरे न चार्पितं कर्म यदप्यकारणम्। नैष्कर्म्यमप्यच्युत भाववर्जितं शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शाश्वतपत्रमीश्वरे अर्पितकर्म यदप्यकारणम् कर्म यदप्यकारणम् अगला श्लोक। This is 1.5.17. त्यक्त्वा न चार्पितं कर्म त्यक्त्वा स्वधर्मम् चरण अम्बुजम् हरेः भजन् अपक्वः अथ पतेत् ततः यदि यत्र क्व वा अभद्रम् अभूत अमुष्य किम कः वा अर्थः आप्तः अभजताम् स्वधर्मतः। लाइन बाय लाइन। त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन्न पक्वोऽथ पतेत् ततो यदि इसे ब्रेक करके बोलता हूँ, थोड़ा सा टफ है।
भजन न पक्वोथ भजन्यपकोऽथ पते ततो यदि पतेतो यदि यदि भजन न पक्वोथ पते ततो यदि भजन्यपकोऽथ पतेतो यदि यत्र क्व वा भद्रम यत्र भद्रम् अभूद अमुष्य किम अमुष्य किम यत्र क्व वा भद्रम अभूद अमुष्य किम यत्र क्वा भद्रम् अभूत् अमुष्य किम को वार्थ आप्तो भजताम आप्तो भजताम् स्वधर्मतः स्वधर्मतः को वार्थ आप्तो भजताम स्वधर्मतः को वार्थाप्तो भजताम् स्वधर्मतः को वार्थ आप्तो भजताम स्वधर्मतः को वार्थाप्तो भजताम् स्वधर्मतः। दो लाइन ध्यान से सुनकर अच्छी से दोहराना। त्यक्त्वा सधर्मं चरणाम्बुजं हरेः भजन्न पक्वोऽथ पतेत् ततो यदि त्यक्त्वा सधर्मं चरणाम्बुजं चरणाम्बुजं हरिः ततो यदि। सेकंड लाइन थोड़ा टफ है, ध्यान से दोहराना। भजन्न पक्वोऽथ पतेत् ततो यदि भजन्न पक्वोऽथ पतेत् ततो यदि। नेक्स्ट टू लाइन्स। यत्र क्व वा भद्रम अभूत अमुष्य किम यत्र क्वा भद्रम् अभूत् अमुष्य किम्। यत्र क्व वा भद्रम अभूदमुष्य किम यत्र क्वा भद्रम् अमुष्य किम को वार्थ आप्तो भजतां स्वधर्मतः को वार्थ भजतां स्वधर्मतः। दोनों लास्ट दो लाइन एक साथ। यत्र क्व वा भद्रम अभूत अमुष्य किम को वार्थ आप्तो भजतां स्वधर्मतः यत्र क्वा भजतां स्वधर्मतः। पूरा श्लोक ध्यान से सुनकर अच्छी तरह से दोहराओ। त्यक्त्वा सधर्मं चरणाम्बुजं हरेः भजन्न पक्वोऽथ पतत् ततो यदि यत्र क्व वा भद्रम् अभूदमुष्य किम को वार्थ आप्तो भजतां स्वधर्मतः त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन्यापकोऽथ पतेत् ततो यदि। यत्र क्वा वा भद्रम् अभूत् अमुष्य किम वार्थाप्तो भजतां स्वधर्मतः। Translation. One who has forsaken his material occupations
to engage in the devotional service of the Lord may sometimes fall down while in an immature stage. Yet, there is no danger of his being unsuccessful. On the other hand, a non-devotee, though fully engaged in occupational duties, does not gain anything. हरे कृष्ण. ट्यून में सीखेंगे लाइन बाय लाइन. सेम त्रुष्टुप छंद. त्यक्त्वा सधर्मं चरणाम्बुजं हरेः त्यक्त्वा सधर्मं चरणम्बुजं हरिः त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः त्यक्त्वा स्वधर्मं चरणम्बुजं हरिः भजन्न पक्वोऽथ पतेत्ततो यदि भजन्न पक्वोऽथ पतेत्ततो यदि यत्र क्व वा भद्रम् अभूत् अमुष्य किम् यत्र को भद्रमभूतमुष्य किम् यत्र क्व वा भद्रमभूदमुष्य किम् यत्र को भद्रमभूतमुष्य किम् को वार्थ आप्तो भजतां स्वधर्मतः को वार्थ भजतं स्वधर्मतः को वार्थ आप्तो भजतां स्वधर्मतः को भजतं स्वधर्मतः. 2 lines. त्यक्त्वा सधर्मं चरणाम्बुजं हरेः भजन्न पक्वोऽथ पतेत्ततो यदि त्यक्त्वा स्वधर्मं स्वधर्मम्बुजं हरिः भजन्न पक्वोऽथ पतेत्ततो यदि त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन्न पक्वोऽथ पतेत्ततो यदि स्वधर्मं चरणम्बुजं हरेः भजन्न पक्वोऽथ पतेत्ततो यदि यत्र क्व वा भद्रम् अभूत् अमुष्य किम् को वार्त आप्तो भजतां स्वधर्मतः यत्र को भद्रमभूतमुष्य किम् को वार्थ भजतं स्वधर्मतः यत्र क्व वा भद्रम् अभूदमुष्य किम् को वार्थ आप्तो भजतां स्वधर्मतः यत्र भद्रमभूतमुष्य किम् को वार्थ भजतं स्वधर्मतः. पूरा श्लोक ध्यान से सुनकर दोहरा. त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन्न पक्वोऽथ पतेत्ततो यदि यत्र क्व वा भद्रम् अभूदमुष्य किम् को वार्थ आप्तो भजतां स्वधर्मतः त्यक्त्वा स्वधर्मं चरणम्बुजं हरेः भजन्न पक्वोऽथ यदि यत्र क्व वा भद्रमभूतमुष्य किम् को वार्थ भजतां स्वधर्मतः. More time. त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन्न पक्वोऽथ पतेत्ततो यदि
यत्र क्व वा भद्रम् अभूदमुष्य किं को वार्थ आप्तो भजतां स्वधर्मतः त्यक्त्वा स्वधर्मं स्वधर्मं चरणाम्बुजं जं हरेः भजन् भजन् प्रबोधपते प्रबोधपते ततो यदि यत्र क्व वा भद्रम् अभूतमुष्य किं वार्थयतां स्वधर्मतः। आज का श्लोक मेरे से एक बार पारायण होगा, सिर्फ ध्यान से सुनना। 1.5.11 तद्वाग्विसर्गो जनताग विप्लवः यस्मिन् प्रतिश्लोकमबद्धवत्यपि नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः। 1.5.12 नैष्कर्म्यमप्यच्युत भाववर्जितं न शोभते ज्ञानमलं निरञ्जनम् उत पुनः शश्वदभद्रम् ईश्वरे न चार्पितं कर्म यदप्यकारणम्। 1.5.17 त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन्न पक्वोऽथ पतेत् ततो यदि यत्र क्व वा भद्रम् अभूदमुष्य किं को वार्थ आप्तो भजतां स्वधर्मतः। Now repeat after me. Hare Krishna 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 Hare Hare हरे हरे कृष्णा कृष्णा हरे कृष्ण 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 हरे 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 Hare Rama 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 Hare Hare हरे हरे राम राम हरे हरे राम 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 हरे